भविष्यपुराणम् उत्तरपर्व एकाधिकद्विशततमोऽध्यायः घृताचलदानविधिवर्णनम्। श्रीकृष्णोवाच अथात सम्प्रवक्ष्यामि घृताचलमनुत्तमं तेजोमृतमयं दिव्यं महापातकनाशनम्। 50 घृतकुम्भानाम् उत्तमस्याद्घृताचलः मध्यमस्तु तदर्धेनावरस्मृतः। अल्पवित्तस्तु कुर्वीत यथाशक्त्या विधानतः। विष्कम्भपर्वतांस्तद्वच्चतुर्भागेन कल्पयेत्। शालेयतण्डुलानां च कुम्भांश्च परिविन्यसेत्। करेत् संहतानुच्चान् यथाशोभं विधानतः। वेष्टयेत् शुक्लवासोभिरिक्षुदण्डफलादिकैः धान्यपर्वतवच्चेषं विधानमिह पट्यते। अधिवासनपूर्वं च तद्वद्धोमं सुरार्चनम्। प्रभातायां तु शर्वर्यां गुरवे विनिवेदयेत्। विष्कम्भपर्वतांस्तद्वत् रुद्विग्भ्य शान्तमानसः। मन्त्रेणानेन कौन्तेय तच्छृणुष्व वदामि ते। संयोगाद् घृतमुत्पन्नं यस्मादमृततेजसे तस्माद् घृताचलश्चास्मात् प्रीयता मम शङ्करः। तस्मात् तेजोमयं ब्रह्म घृते नित्यं व्यवस्थितं। घृतपर्वतरूपेण तस्मान्न पाहि भूधर। अनेन विधिना दद्याद् घृताचलमनुत्तमं महापातकयुक्तोऽपि लोकमायाति शाङ्करम्। हंससारसंयुक्ते किङ्किणी जालमालिते विमाने अप्सरोभिश्च सिद्धविद्याधरैर्वृतः। विहरेत् पितृभिः सार्धं यवदाभूतसम्प्लवम्। अजाचलं प्रचलकुण्डलसुन्दरीभिः संसेव्यमानमिह ये वितरन्ति मर्त्याः। स्वर्गं सुरेन्द्रभवनं भवसन्निधिं वा स्नेहानुबन्धमचलं भवतीति सर्वम्। स्नेहानुबन्धमचलं भवतीति सर्वम्। इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे घृताचलदानविधिवर्णनं नामैकाधिकद्विशततमोऽध्यायः।